ओम गणनाथ सरस्वती रविशुक्रः बृहस्पतीन् पंचेतान् सस्मरे नित्यं वेदवाणीं प्रवर्तयेत्। हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्तुष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदाः त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमञ्ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानेनीयते भीषुभिर्वार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातो स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वस्येषानो यदन्येनातिरोहति एतावानस्य महिमातो जायास्य पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोषेहा भवत् पुनः ततो विख्वं व्यक्रामस्य सनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्मादज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यददुः कतिदाभ्य कल्पयन्न मुखं किमस्यासीत् किं बाहो किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्रान्द्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुं शेष्णोर्द्यवौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वाना नवध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते अनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाद्भ्यः संभृतः पृथिव्यैरसास विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् त्वमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आत्मति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो
नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीशते लक्ष्मी च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तं विष्णन्निखाण मुम्मयिखाण सर्वलोकं मयिखाण हरि ओं आसु शिशानो ब्रकभो न भीमो घनाघनः चोवणस्य रेखणीनां संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेण जिष्णुना जुत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तसहद्भं युधो नरैख्वस्तेन विष्णा सैख्वस्तैः सनिखङ्गिभिर्वशी सगुंसृष्टा सयुध इन्द्रो गणेन सगुंसृष्टजिसोमपाबाहु सरदुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रा अपवाधमानः प्रभञ्जसेनाः प्रमिडो युधा जयन्नस्माकमेद्य वितारथानां बलविज्ञायस्तविरः प्रवीरः सहस्वान्वाजी सहमानौग्रह अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठगोवित गोत्रविदङ्गोविदं वज्रबाहुञ्जयन्तमज्मिप्रमिणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंरबध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रतिनाखाड्डयुध्यो अस्माकगुंसेना अवतु प्रियोस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजज्ञः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्दोग्रह्म महामनसां भुवनच्यमानां घोखो देवानां जयतामुदस्तात् उद्धरेखयमघवन्नायुधानुसतुनां मामकानां मनागुंसे उद्रतन्वाजिनान् वाजिनान् निद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते कुद्दजे सुस्माकं जायिखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त समा उदेवा अवताहवेखु अमीखान् चित्तं प्रतिलोभयन्ति ग्रहाणाज्ञान्यप्वे परेहि अभिप्रेहि निर्दह हृत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सरभ्ये ब्रह्म सगुंसिते गच्छान् मित्रान् प्रद्युसुमामीखा कञ्चनोचिकः प्रेता जयता नरेन्द्रो वः सर्वजच्छतु ग्रावः सन्तु बाहवो नादृश्या यथा सत असौजासेनामरुतः परेषामभ्येतिन ओजसा स्पर्धमाना ताङ्गूहततमसा पप्रतेन जथामि अन्यो अन्नन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाः शर्म जच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनान्वस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवां मदन्तु हरि ओं बृहत्पिबतु सौम्यं मध्वायुर्ददज्ञपतावविहृतं वातजूतो जो अभिरक्षति त्वना प्रजाः पुकोखपुरुधा विराजति उद्युतञ्जातवेद सन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षशाभुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्यावद्भर्जुवागतगुंरथेन सूर्यतुता मध्वाजज्ञगुंशमञ्जाते तं प्रज्ञथा यं वेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथेमथा ज्येष्ठता तिम्बरिः खदगुंस्वर्विदं प्रतीचीनं व्रजनन्दोहसेदुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्कृष्णिगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं संगमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदधे कुसुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभित्वे मनीका जदद्दकच्च वृत्तहन्नुदगाभिसूर्य सर्वन्तदिन्द्रते वसे तरणिर्सदरे सतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्यं मध्याकर्तोर्विततगुं संजभार जद्देदयुक्तहरितः सदस्तादाद्रात्रिवासस्तनुतैषिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यदृशदस्य पाजः कृष्णमन्यधरितः संभरन् बड़महा असि सूर्य बड़ादित्य महा असि महस्ते सतो महिमापनस्य ते धादेव महा असि बट सूर्य स्रवसा महा असि सत्रादेव महा असि मनः देवानां सूर्यः पुरोहितो विभुज्योतिर्दाभ्यं श्रायन्तैव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीदिं दिया देवा उदिता सूर्यस्य निर्गुंहसः पिप्रिता निर्वद्यात् तन्नो वित्रो वरुणो मामहन्तामदितिः सिन्धुः
पृथिवी उतद्यौ हौवा कृष्णेन रजसा वर्तमानो निवेशयन्नमृतन्मृतञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् ॐ भू ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवौतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुरुमाहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्चापदामसि जथा नः सर्वं जगदयक्ष्मगुंसुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयः सर्वास जातु धान्योधराचिः परासुव असौ च स्ताम्रो अरुणौ तु बभ्रुः सुमङ्गलः जे चैन गुंरुद्राभितोऽध्यक्षुश्रिताः सहस्रशो वैखा गुंहेडयीमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृसन्नदृसन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीरुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्तुमभयोराज्ञोर्जाम्म जासते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणमा उत अनेसन्यस्य जायखव आभुरस्य निखङ्गतिः जाते हेतिर्मि दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मानुणुक्तु विश्वतः अथौ जैखुदिस्तवारे अस्मिन् निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव परमे नमस्ते आयुधायानातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियासन्नो रुद्ररेरिख मानस्तोकेतनये मान आयुखि मानो गोखुमानो अश्वे खुरीरिखः मानो भीरानिद्रभामिनो बधीर्हविखमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुसाय व्याधिने नानां पतये नमो नमो भुवस्य हेते जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यैवनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सयमानाय निव्याधनाव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणैकदिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिघागुंशद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्कञ्चरद्भ्यो विकृन्तानां पतये नमः नमो शृणीगिरे गिरिचराय कुलुञ्चानां पतये नमो नम इकुमद्भ्यो धन्वायभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्यो आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो दाद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आभ्याधिनीभ्यो विदन्तिभ्यश्च वो नमो नमो गणाभ्यस्त्रिमतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो वर्वकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च गुप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीदुष्टमाय च घुमते च नमो हृष्वाय च वामनाय च नमो बृहते च बर्खीयसे च नमो वृद्ध्याय च सवृद्धे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शिभ्याय च नमः ऊर्म्याय चावशन्याय च नमो नादेयाय च
दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगलभ्याय च नमो जगन्याय च बुधन्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुखेनाय च आसुरथाय च नमः सूराय चावभेदिने च नमो विल्विने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च गुदिमते नमः श्रीघ्ने सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो विघ्राय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च नमो वात्याय च रेखम्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च वसुपतये च नमो उग्राय च भीमाय च नमो ग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्भ्याय च फेन्याय च नमः चिकत्याय च प्रभाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रवत्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमो काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हृत्याय च नमो पागुंशभ्याय च रस्याय च नमो लोप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमो उद्गुर्माणाय च अभिघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकिद्भ्यो धनुष्किद्भ्यश्चवो नमो नमो वहकिरिकेभ्यो देवानां हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अंधसस्पदे दरिद्र नीललोहितव आसां प्रजानां येषां पशून्मांग रेक् भेङ्रोङ्मोचन किंचना मम तव द्रापे अंधसस्पदे दरिद्र नीललोहितव आसां प्रजानां येषां पशूनां मा भेर्मांग रोङ्मोचन किंचना मम तव इमा रुद्राय तव शेखपर्दिने चैद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवातनोः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजी तयानो मृड्जीवसे परिनो रुद्रस्य हेतुर्वृणुक्तु परिते कस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुकवीडवस्तोकायतनो याय मृडमीडुष्टम शिवतम शिवो नः शुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वशान् आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो निमस्मिन्निवपन्तु ताः सहस्राणि सहस्रो बाहो तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रादिभूम्यां ते खागुं सहस्रजोजने वदन्वानि तन्वसि अस्मिन् महत्यर्णवे अंतरिक्षे भवादिते खागुं सहस्रजोजने वदन्वानि तन्वसि नीलग्रीवाहास्तिकण्ठा दिवगुं रुद्रापसृताः ते खागुं सहस्रजोजने वदन्वानि तन्वसि नीलग्रीवाहास्तिकण्ठाः सर्वा अधः क्षमाचराः ते खागुं सहस्रजोजने वदन्वानि तन्वसि जे वृक्षे कुशस्पिञ्जरा नीलग्रीवा विलोहिताः ते खागुं सहस्रजोजने वदन्वानि तन्वसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते खागुं सहस्रजोजने वदन्वानि तन्वसि जे पथां पथि रक्षय ऐलवृदा आयुर्दः ते खागुं सहस्रजोजने वदन्वानि तन्वसि जे तीर्थानि प्रचरन्ति श्रकाहस्तानि कङ्गिणः ते खागुं सहस्रजोजने वदन्वानि तन्वसि जे नेखु विदन्ति पात्रे खूपिबतो जनान्नो ते खागुं सहस्रजोजने वदन्वानि तन्वसि जयेतावन्तश्च भूयागुं सस्तदिशो रुद्रावितस्तिरे ते खागुं सहस्रजोजने वदन्वानि तन्वसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरखिमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तु नो द्वेषितमेकाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जे खाम्बादविकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तु नो द्वेषितमेकाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे कामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तु नो द्वेषितमेकाञ्जम्बे दद्मः ओम स्वः ओम भुवः ओम भूः
हरि ओम वयगुं सोमवृते तवनस्तनोः विवृतः प्रजावन्तः सचेमहि एकत्ते रुद्रभागः सहस्रस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभाग आखुस्ते पशुः अवरुद्रमदीमजवदेव त्र्यम्बकं जथानो वस्य संस्कृत्यथानः श्रेयसंस्कृत्यथानो व्यवसाययात् भेगजमसि भेगजङ्गवे स्वाय पुरुखाय भेगजं सुगम्येकाय मेषे त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं वेदनम उर्वारुकमेव बन्धनान्दितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवततधन्वापि नाकावसः कृत्तिवास ऐकुंषन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं जद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं शिवो नामा शिशुवधितिस्ते पिता नमस्ते अस्तु मामा हिगुंसिः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोकाय सुप्रजास्त्वाय सुवीर्याय हरिः ओम उग्रस्य भीमस्य ध्वान्तस्य धुनिस्य संवासाभियुगवाच विक्षिपः स्वाहा अग्निगुं हृदये नासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वतष्णाभ्यामीशानमन्युना महादेवमन्तः परसभ्येनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंहीनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भुवस्य कण्ठगुंदृश्यान्तः पार्श्व्य महादेवश्च जत्कृत्सर्वस्य वनिष्ठुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तपते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्राश्चित्यै स्वाहा भेगजाय स्वाहा जमाय स्वाहा अंतकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यां स्वाहा हरिः ओम वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रुवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुष मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जज्ञेन कल्पन्तां ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थीनि च मे परो गुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे जज्ञेन कल्पन्तां ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे पामश्च मे मश्च मे भश्च मे जयिमा च मे महिमा च मे परिमा च मे प्रतिमा च मे बर्हिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जज्ञेन कल्पन्तां सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महच्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जज्ञेन कल्पन्तां ऋतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तञ्च मे नमृत्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाच मे सुदिनञ्च मे जज्ञेन कल्पन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मे जज्ञेन कल्पन्तां संच मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविडञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जज्ञेन कल्पन्तां ऊर्ग च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्धिश्च मे सपीतिश्च मे कृष्टिश्च मे वृष्टिश्च मे जैत्रञ्च मे औद्भिद्यञ्च मे जज्ञेन कल्पन्तां रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे चित्तञ्च मे नञ्च मे छुच्च मे जज्ञेन कल्पन्तां वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च मृद्धञ्च मृद्धिश्च मे कृप्तञ्च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कल्पन्तां प्रियश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे रमश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्ञेन कल्पन्तां हस्माच मे मृत्तिकाच मे गिर्यश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीशञ्च मे द्रपुच मे जज्ञेन कल्पन्तां अग्निश्च मे आपश्च मे वीरुधश्च मे ओखयश्च मे कृष्णबच्चाश्च मे ग्राम्याश्च मे पशुवारण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतिश्च मे जज्ञेन कल्पन्तां
वसु च मे वसति च मे कर्म च मे शक्ति च मे थमश्च मे हेमश्च मे त्याज मे गतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसति च मे कर्म च मे शक्ति च मे अर्थश्च मे हेमश्च मे त्याज मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथ्वी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे दीपतिश्च मे उपागुंशुश्च मे अन्तर्जामश्च महेन्द्रवायवश्च मे मैत्रा वरुणश्च मे अश्विनश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे मंथी च मे जदनेन कल्पन्ताम् आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्निवतश्च मे हारियोजनश्च मे जदनेन कल्पन्ताम् श्रुतश्च मे तमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिग्वणे च मे पूतभृच्च माधवनीयश्च मे वेदिश्च मे परिश्च मे पपृथश्च मे सुखाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे गुलयः शक्करयो दिशश्च मे जदनेन कल्पन्ताम् अमृतञ्च मृतवश्च मे तपश्च मे संवत्सरश्च मे हूरात्रे ऊर्वष्टि मे बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रियस्त्रिंशश्च मे जदनेन कल्पन्ताम् चतस्रश्च मे टोश्च मे द्वादश च मे खोटश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे एकत्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे जदनेन कल्पन्ताम् त्र्यविश्च मे दित्यवार्च मे दित्योहि च मे पंचाविश्च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्जवार्च मे तुर्जोहि च मे जदनेन कल्पन्ताम् पष्टवार्च मे पष्टोहि च मुख्या च मे वसा च मे ऋखवश्च मे वेहश्च मे नड्वाश्च मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वशवे स्वाहा हर्पतये स्वाहा हे बुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा विनगुंसिनान्त्यायनाय स्वाहान्त्याय भवनाय स्वाहा भुवनशपतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणमित्राय यजन्ता सृजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुंश्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां गुंस्वरयज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वरदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा हरिः ओं ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः साहुजौ मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयशिमनशो वातितृणं बृहस्पतिर्मे तद्ददातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कया नक्षत्र आभुवदूति सदा वृतः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता चरित्रिणां शतं भवास्युतिभिः कया तन्नोत्या बृन्दसे वृखन्न कया स्तोत्रिभ्य आवर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्य अभिवरिखतु अहानि संभवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इंद्राग्नि भवतां भवोभिः सन्न इंद्रा वरुणाराधव्या सन्न इंद्रा पूकणा वाजसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवीरविष्टयापो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथ्विनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो हिष्टामयो भुवस्थान ऊर्जे दधातनः महेरणाय चक्षसे जो वः शिवतमो रसस्य भाजयते हनः उसतीरिव मातर तस्मा अरङ्गमामवो जस्य
सूर्याय चिन्वतो आपो जनजथा च नो द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुङ्गमा मित्रस्य मा चक्षुका सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुका समीक्षामहे धृते द्रिगुङ्गमा जोक्ते सन्दृशिभ्या संयोक्ते सन्दृशिजेभ्या सम्म नमस्ते हर्षे शोचिके नमस्ते अस्त्वर्जिके अन्यास्ते अस्मत्तपन्तु हेतय पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्ने अस्तु अतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः सुमित्रियान् आपोखदयः सन्तु द्रुमित्या तस्मै अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओं स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं पयः पृथिव्यां पयो खदिकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिशः सन्तु मह्यं विष्णोरराटमशि विष्णोः स्नप्सेस्तो विष्णोः शूरशि विष्णो ध्रुवोषि वैष्णवोषि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवश्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्योत घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा शिवो नाम शिश्वधितिस्ते पिता नमस्ते अस्तु मामाय गुंसे निवर्तयाम्यायुखे नाद्याय प्रजननाय राय स्वोघाय सुप्रजास्त्वा